पाहि नो अग्न एनसे स्वाहा। पाहि नो विश्ववेदसे स्वाहा। यज्ञं पाहि विभावसो स्वाहा। सर्वं पाहि शतक्रतो स्वाहा। पाहि नो अग्न एकया पाह्योत द्वितीयया पाह्योर्जं तृतीयया पाहि गेर्भिश्च तसृभिर्वसो स्वाहा। यच्छन्दसामृषभो विश्वरूपश्छन्दोभ्यश्छन्दागस्या विवेश स चागं यज्ञः पुरो वाचोपनिषदिन्द्रो ज्येष्ठ इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवश्छन्द ॐ। नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणं धारयता भूया संकर्णजो श्रुतं माच्योढ्वं मम मश्य ॐ। ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपोदमस्तमश्चमस्तपो दानं तपो यज्ञं तपो भूर्भुवः सुवर्ब्रह्मैतदुपास्यैतत्तपः। यथा वृक्षस्य सम्पुष्पितस्य दूराद् गन्धो वा एवं पुण्यस्य कर्मणो दूराद् गन्धो वाति। यथासि धारां कर्तेव हितामवक्रामे यद्युवे युवे हवा विह्वयिष्यामि कर्तं पतिष्यामीत्येवमृतादात्मानं जुगुप्से।